नमस्ते प्रिय प्रेक्षकाः। अत्र वेदव्यास विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समृद्धतः दशमः श्लोकः अहमत्र पठामि। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। अथ श्लोकस्य पदच्छेदः। तम् उवाच हृषीकेशः प्रहसन् इव भारत सेनयोः उभयोः मध्ये विषीदन्तम् इदं वचः। अथ श्लोकस्य अस्य अन्वयः। हे भारत, उभयोः सेनयोः मध्ये विषीदन्तं तं हृषीकेशः प्रहसन् इव इदं वचः उवाच। अथ श्लोकस्य अस्य आशयः अथवा सारांशः। सञ्जयः इत्थं धृतराष्ट्रं प्रति उवाच, भो राजन्, उभयोः सेनयोः मध्ये सविषादम् उपविष्टम् अर्जुनं प्रति मन्दस्मितेन सह भगवान् कृष्णः इत्थम् उवाच। धन्यवादः।